तथा सुप्रतनैवेद्यं स्वाहा ततस्तरणमसि स्वाहा प्राणाय स्वपानाय स्वाभ्याय स्वसमाय स्वाहा कर्मदार्थे नमाचमनीयं स्वाहा मुखशुद्ध्यार्थे प्रमोदामपुष्पं समर्पयामि। आचमनीयं समर्पयामि। हस्ते पुष्पाङ्कितं गृहीतं प्रार्थये। आयुर्देहि, यशो देहि, श्रियं देहि त्वमेव च, पुत्रं पौत्रं च देहि मे गणनायक। यस्य पत्नी मेघा सिन्धुसागरमन्निका कक्षो समुद्रगस्तान अस्मै त्वयात्मने नमः। सूर्यसोमदारगज्ञ जीवभृगुविराहवं ये प्रयते प्रयच्छन्तु ममायुर्गातः। इन्द्रादेव सुरा सर्वे सर्वमन्दारभूषिता अविष्टाफलदा सन्ता दिक्पालं पातमां सदा सदा ग्रामन्द्रे देवी सर्वलोकहितैषिणी। अभिप्रेतार्थसिद्ध्यार्थं पूजितोऽसुरै सर्वविघ्नविनाशाय गणाधिपतये नमः। सुखितो भव। सब छोटो है ना। ॐ पुण्याहं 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 स्तुत्यापयामि सुतां ब्राह्मणेभ्यो शुभं भवतु। राजर्जानं शान्तिर्भवति। सुनन्यहं कमलायम् अत्रे उपप्रासन्नादित्य नारायण देव शर्मणाः कनिष्ठपत्न्याधारण दिव्याः श्रीमातुः सङ्गीताकिरण मातृभ्रातृपितृपौत्रपौत्रादि सकल गोत्र कुटुम्ब परिवार ऐश्वर्य प्राप्त्यार्थं करिष्यमाण स्वगृहे वास्तु सकल दोषरिष्ट निवारणार्थं भगवान् श्री हनुमान सकलारविन्द सुप्रीत्यार्थं राम परिवारस्य स्वास्थ्यलाभार्थं सदा हनुमान स्वास्थ्यलाभ प्राप्त्यार्थं श्री हनुमान चालीसा पारायण कर्मारंभ क्रियते। तदा तदा वार संयोगरूपिणिका सहस्तापणजा भवन्तु। शुभं भवतु, शुभं भवतु, शुभाय भवतु। ताम्रपात्रे कुसुमोटकगन्धं तुलसीदलं गृहीत्याह संकल्पमाचार्य। विष्णु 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 गङ्गेश्वर गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले भव प्रया गङ्गा प्रभा पुष्कराणि च एतानि पुण्यतीर्थानि चालीसा पारायण पूजार्चन कर्मारंभ क्रियते। संकल्पतिर्भवन्त्य श्री विष्णु विष्णु विष्णु। शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये। सर्वविघ्नोपशान्तये सर्वकल्याणं भागं यत्र जायते। पुरुषोत्तम नित्यं भजामि शरणं। हरीशं गदापाणि द्वारकानयास्तुतो गोविन्द पुनरीकाक्ष रक्षणं शरणागतः। श्री विष्णु विष्णु विष्णोः अद्य यापनिष्ठो प्रदेशे पुण्यनिषुभूतेः अद्य फाल्गुनमासे शुक्लपक्षे चतुर्थ्यायां तिथौ, अद्य चतुर्थ्यायां तिथौ, अद्य शौरिवासरे रेवती नामधेयनक्षत्रे मीनराशि कुम्भराशि एवं यथास्थानावस्थे भौमादि ग्रहत्वगलमुहूर्तकालगंसिकेषु एवं च निष्ठायां सुवर्णिदधुः अत्र सुगोत्रास्मादित्य नारायण कनिष्ठ भग्नराधारणदिव्याः मातृसङ्गीताकिरणदिव्याः मातृ भर्तृ पितृ पौत्र पौत्रा सकल कुटुम्ब सकल परिवार सकल ऐश्वर्य प्राप्त्यार्थं श्री संकटमोचन हनुमान शुभाशीर्वाद राम परिवार शुभाशीर्वाद लाभार्थं श्री उमा महेश्वर शुभाशीर्वाद लाभ पूर्वक पितृलोक शुभाशीर्वाद प्रत्यार्थं यजमान इष्टदेवता भुवनेश्वरी शुभाशीर्वाद लाभार्थं हनुमान चालीसा पारायण पूजा अर्चन होम कर्म बलिदान संकल्पमहं कुर्वेतं गतबुधिया संकल्पमहं करिष्ये। तन्मध्ये मातृपूजा आभ्यधिक श्राद्ध कर्मारंभ क्रिय। वसुधाराभ्यधिक श्राद्ध कर्मं संकल्पमहं करिष्ये। अस्मिन् संकल्पे कर्म सिद्धिरस्तोत्र प्रवार संयोग एकासहस्ता फलदा भवन्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु। यच्चाकृतं सर्वं भगवती ज्योतिरेकं तन्मनो शिव संकल्पमस्तु, तन्मनो श्री शिव संकल्पमस्तु। भूर्भुवस्त्वाः गणपति गौरी पद्मा मेधा सृजा पितृविजयाजय स्पहा स्पदा तुष्टपुष्टि क्षमा तुष्ट्यात्मका कुलदेवताभ्यो नमः। यदा देवतमा वैद्य तत्र आगच्छ। भूर्भुवस्त्वा गणपति पुरुषपूज्या दष्टास्मात्मभ्यो नमः। गन्धो नमः। भूर्भुवस्त्वा भूर्भुवस्त्वा गणपति पुरुषपूज्या दष्टास्मात्मभ्यो नमः। यथा विभाग संवृत नैवेद्यं स्वाहा नैवेद्यं ते आचमनीयं स्वदा। ॐ क्लीं दुर्गमाधवाभ्यं नमः। क्लीं दुर्गमाधवमात्रागच्छ। ॐ क्लीं दुर्गमाधवाभ्यं गन्धो नमः। ॐ क्लीं दुर्गमाधवाभ्यं पुष्पाणि। ॐ क्लीं दुर्गमाधवाभ्यं धूपस्वाहा दीपस्वाहा। ॐ क्लीं दुर्गमाधवाभ्यं नमः। तथा विभागे संवृत नैवेद्यं स्वाहा नैवेद्यं ते आचमनीयं स्वदा। उगिभ्रमुखशुद्ध्यार्थे कमलताम्बलं नमः। ताम्बलं ते आचमनीयं नमः। वन्देऽहं हीनकर्मां तव कृतकरणं दीतबद्धौ प्रदीप्तौ ध्यानं ज्ञानं च नास्ति तव चरणसेवा वर्णये जातमूढं पापाति कर्मजाले पतति मति सदा प्रार्थये दीनबन्धु त्राहि त्राहि त्वमेवं तव पदशरणं वासुदेवं नमामि। पुन्नाशा पुण्यसङ्काशा पुन्नादेवी मनोरथा। पूर्णकुम्भ प्रसादेन पूजा मे सफलं कुरु। आवाहनदेवताभ्यो नमः। पुष्पाञ्जलिं समर्पयामि। श्रियादिवसुदेवताभ्यो नमः। ॐ श्रियादिवसुदेवताभ्यो नमः। गन्धपुष्पेण प्रियन्ताम्। Veg Om. ଆରମ୍ଭ କରିବା। କଣ ବିଷୟ?